गोत्रोद्भवस्य श्रीरामयशवन्तनामधेयस्य अश्विनी नक्षत्रे जातस्य क्षेमस्थैर्यधैर्यारोग्यैश्वर्यावृद्ध्यर्थं यजमानस्य जन्मदिनमहोत्सव शुभसमये सम्पूर्ण आयुर्देवतानुग्रह सिद्ध्यर्थम् अन्योन्य ब्राह्मण सहायेन आयुष्य सूक्त पारायण पूर्वक ब्राह्मण वेदाशीर्वचनं करिष्ये। पवित्रवते ते ते पवित्रवते पवित्रेण पवित्रेण पवित्रवते ते ते पवित्रवते पवित्रेण पवित्रपदे पवित्रेण पवित्रेण पवित्रपदे पवित्रपदे पवित्रेण यस्मै यस्मै पवित्रेण पवित्रपदे पवित्रपदे पवित्रेण यस्मै शतमानं भवति शतायुः पुरुषश्चेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। आयुर्देवतानुग्रह सिद्धिद्वारा संपूर्ण शरीर आयुरारोग्यैश्वर्याभिवृद्धिरस्तु। इष्टदेवता कुलदेवता अनुग्रह सिद्धिद्वारा यजमानस्य।